श्रीगणेशाय नमः। अथ श्री विष्णोरष्टोत्तरशतनामस्तोत्रम्। विष्णोर्जिष्णोर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धो रादिदेवोदितेः सुतः। पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः। कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः। हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः। रामो विरामो विरजो रावणारे रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः। धर्मेशो धरणीनाथो ध्येयो धर्मभृतां वरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्ष्यः कुलविनाशकः। जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा जानकी वल्लभो देवो जयरूपो जलेश्वरः। क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारे वाहनो विष्टरस्रवाः। माधवो मधुरानाथो मोहदो मोहनासनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः। सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः। हयग्रीवो जितरिपो रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः। साम्यः सौम्यप्रदः सृष्टा विश्वक्षेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः। रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम्। सर्वपापहरं पुण्यं विष्णोर्मिततेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं। सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः। तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। विष्णोर्जिष्णोर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धो रादिदेवोदितेः सुतः। पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः। कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः। हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः। रामो विरामो विरजो रावणारे रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः। धर्मेशो धरणीनाथो ध्येयो धर्मभृतां वरः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः। कौसल्यानन्दनः श्रीमान् रक्ष्यः कुलविनाशकः। जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा। जानकीवल्लभो देवो जयरूपो जलेश्वरः। क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा। शेषशायी पन्नगारे वाहनो विष्टरस्रवाः। माधवो मधुरानाथो मोहदो मोहनासनः। दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः। सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः। नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः। हयग्रीवो जितरिपो रूपेन्द्रो रुक्मिणीपतिः। सर्वदेवमयः श्रीशः सर्वाधारः सनातनः। साम्यः सौम्यप्रदः सृष्टा विश्वक्षेनो जनार्दनः। यशोदातनयो योगी योगशास्त्रपरायणः। रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः। इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम्। सर्वपापहरं पुण्यं विष्णोर्मिततेजसः। दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं। सर्वसम्पत्करं सौम्यं महापातकनाशनं। प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः। तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। विष्णोर्जिष्णोर्वषट्कारो देवदेवो वृषाकपिः। दामोदरो दीनबन्धो रादिदेवोदितेः सुतः। पुण्डरीकः परानन्दः परमात्मा परात्परः। परशुधारी विश्वात्मा कृष्णः कलिमलापः। कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः। हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः। हृषीकेशो प्रमेयात्मा वराहो धरणीधरः। वामनो वेदवक्ता च वासुदेवः सनातनः। रामो विरामो विरजो रावणारे रमापतिः। वैकुण्ठवासी वसुमान् धनदो धरणीधरः। धर्मेशो धरणीनाथो ध्येयो धर्मभृतां वरः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः। कौसल्यानन्दनः श्रीमान् रक्ष्यः कुलविनाशकः। जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा। जानकीवल्लभो देवो जयरूपो जलेश्वरः। क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा। शेषशायी पन्नगारे वाहनो विष्टरस्रवाः। माधवो मधुरानाथो मोहदो मोहनासनः। दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः। सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः। नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः। हयग्रीवो जितरिपो रूपेन्द्रो रुक्मिणीपतिः। सर्वदेवमयः श्रीशः सर्वाधारः सनातनः। साम्यः सौम्यप्रदः सृष्टा विश्वक्षेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः। रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम्। सर्वपापहरं पुण्यं विष्णोर्मिततेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं। सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः। तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। विष्णोर्जिष्णोर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धो रादिदेवोदितेः सुतः। पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः। कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः। हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः। रामो विरामो विरजो रावणारे रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः। धर्मेशो धरणीनाथो ध्येयो धर्मभृतां वरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्ष्यः कुलविनाशकः। जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा जानकीवल्लभो देवो जयरूपो जलेश्वरः। क्षीराब्धिवासी क्षीराब्धे तनया वल्लभस्तथा शेषशायी पन्नगारे वाहनो विष्टरस्रवाः। माधवो मधुरानाथो मोहदो मोहनासनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः। सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः। हयग्रीवो जितरिपो रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः। साम्यः सौम्यप्रदः सृष्टा विश्वक्षेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः। रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम्। सर्वपापहरं पुण्यं विष्णोर्मिततेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं। सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः। तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। विष्णोर्जिष्णोर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धो रादिदेवोदितेः सुतः। पुण्डरीकः परानन्दः परमात्मा परात्परः। परशुधारी विश्वात्मा कृष्णः कलिमलापः। कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः। हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः। रामो विरामो विरजो रावणारे रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः। धर्मेशो धरणीनाथो ध्येयो धर्मभृतां वरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्ष्यः कुलविनाशकः। जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा जानकीवल्लभो देवो जयरूपो जलेश्वरः। क्षीराब्धिवासी क्षीराब्धे तनया वल्लभस्तथा शेषशायी पन्नगारे वाहनो विष्टरस्रवाः। माधवो मधुरानाथो मोहदो मोहनासनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः। सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः। हयग्रीवो जितरिपो रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः। साम्यः सौम्यप्रदः सृष्टा विश्वक्षेनो जनार्दनः यशोदातनयो योगे योगशास्त्रपरायणः। रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम्। सर्वपापहरं पुण्यं विष्णोर्मिततेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं। सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः। तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। विष्णोर्जिष्णोर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धो रादिदेवोदितेः सुतः। पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः। कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः। हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः। रामो विरामो विरजो रावणारे रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः। धर्मेशो धरणीनाथो ध्येयो धर्मभृतां वरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्ष्यः कुलविनाशकः। जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा जानकीवल्लभो देवो जयरूपो जलेश्वरः। क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारे वाहनो विष्टरस्रवाः। माधवो मधुरानाथो मोहदो मोहनासनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः। सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः। हयग्रीवो जितरिपो रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः। साम्यः सौम्यप्रदः सृष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः। रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम्। सर्वपापहरं पुण्यं विष्णोर्मिततेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं। सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः। तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। विष्णोर्जिष्णोर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धो रादिदेवोदितेः सुतः। पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः। कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः। हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः। रामो विरामो विरजो रावणारे रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः। धर्मेशो धरणीनाथो ध्येयो धर्मभृतां वरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः। जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा जानकीवल्लभो देवो जयरूपो जलेश्वरः। क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारे वाहनो विष्टरस्रवाः। माधवो मधुरानाथो मोहदो मोहनासनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः। सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः। हयग्रीवो जितरिपो रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः। साम्यः सौम्यप्रदः सृष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः। रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम्। सर्वपापहरं पुण्यं विष्णोर्मिततेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः। तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्।